भाषा शिक्षण में आपका स्वागत है। पूर्व पाठ में हमने यत् तत् शब्दों के बारे में जानकारी प्राप्त किया। इस पाठ में हम और भी कई नए शब्दों के बारे में अभ्यास करेंगे। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतन पाठे वयं यत् तत् यः सः या सा इति विषयं ज्ञातवन्तः। इदानीं वयं नूतन अंशस्य अभ्यासं कुर्मः। यद्यपि मम पिपासा अस्ति तथापि अहं जलं न पिबामि। यद्यपि मम बुभुक्षा अस्ति तथापि अहं फलं न खादामि। यद्यपि धनम् अस्ति तथापि अहं व्ययं न करोमि। यद्यपि लेखनी अस्ति तथापि अहं न लिखामि। यद्यपि पुष्पम् अस्ति तथापि अहं न धरामि। अहं वाक्यद्वयं वदामि। भवन्तः यद्यपि तथापि योजयित्वा वदन्तु। यथा धनम् अस्ति व्ययं न करोति। यद्यपि धनम् अस्ति तथापि व्ययं न करोति। विरामः अस्ति विद्यालयं गच्छति। वदन्तु। यद्यपि विरामः अस्ति तथापि विद्यालयं गच्छति। परीक्षा अस्ति न पठति। यद्यपि परीक्षा अस्ति तथापि न पठति। विद्युत् अस्ति व्यजनं न भ्रमति। यद्यपि विद्युत् अस्ति तथापि व्यजनं न भ्रमति। सः निर्धनः दानं करोति। यद्यपि सः निर्धनः तथापि दानं करोति। समयः नास्ति आगच्छामि। यद्यपि समयः नास्ति तथापि आगच्छामि। सा बुद्धिमती परीक्षायाम् अनुत्तीर्णा। यद्यपि सा बुद्धिमती तथापि परीक्षायाम् अनुत्तीर्णा। इदानीं भवन्तः यद्यपि तथापि एतयोः उपयोगं कृत्वा वाक्यानि वदन्तु। यद्यपि शिरोवेदना अस्ति तथापि पठामि। उत्तमम्। यद्यपि भवती पृच्छति तथापि न स्फुरति। पूर्णं वदतु। यद्यपि भवती पृच्छति तथापि न स्फुरति। उत्तमम्। यद्यपि अहम् उत्तरं जानामि तथापि न लिखामि। यद्यपि कार्यमस्ति तथापि निद्रां करोमि। उत्तमम्। यद्यपि कार्यक्रमः अस्ति तथापि अहं नाटकं न करोमि। यद्यपि मम समीपे पुस्तकं नास्ति अहं पठामि। तथापि अहं पठामि। पूर्णवाक्यं। यद्यपि मम समीपे पुस्तकं नास्ति तथापि अहं पठामि। उत्तमम्। यद्यपि हम क्रीडाङ्गणं गच्छामि तथापि अहं न क्रीडामि। पुनः वदतु। यद्यपि हम क्रीडाङ्गणं गच्छामि तथापि न क्रीडामि। उत्तमम्। यद्यपि अहं शालां गच्छामि तथापि न पठामि। यद्यपि अहं बहु खादामि तथापि स्थूला न भवामि। उत्तमम्। यद्यपि अहं ग्रन्थालयं गच्छामि तथापि पुस्तकं न पठामि। यद्यपि सः अधिकं पठति तथापि स्मरणे न तिष्ठति। पुनः वदतु। यद्यपि सः अधिकं पठति तथापि स्मरणे न तिष्ठति।
यद्यपि अहं शालां न गच्छामि तथापि अहं पाठं जानामि। पाठं जानामि। पूर्णं। यद्यपि अहं शालां न गच्छामि तथापि पाठं जानामि। उत्तमम्। यद्यपि अहम् उत्तरं जानामि तथापि न वदामि। यद्यपि अहम् उत्तरं जानामि तथापि न वदामि। पुनः वदतु। यद्यपि अहम् उत्तरं जानामि तथापि न वदामि। यद्यपि अहं न पठामि तथापि परीक्षां लिखामि। यद्यपि कार्यक्रमः अस्ति तथापि अहं न गच्छामि। यद्यपि मम अनुजा पीडयति तथापि ताम् इच्छामि। पुष्पम्। एकं पुष्पम् अस्ति। फलम्। एकं फलम् अस्ति। पुस्तकम्। एकं पुस्तकम् अस्ति। फेनकम्। एकं फेनकम् अस्ति। दण्डः। एकः दण्डः अस्ति। आसन्दः। एकः आसन्दः अस्ति। स्यूतः। एकः स्यूतः अस्ति। चमसः। एकः चमसः अस्ति। लेखनी। एका लेखनी अस्ति। अङ्कनी। एका अङ्कनी अस्ति। पत्रिका। एका पत्रिका अस्ति। मापिका। एका मापिका अस्ति। कूपी। एका कूपी अस्ति। एकं पुस्तकम्। एकः पुरुषः। एका महिला। पुरतः नपुंसकलिङ्गशब्दः अस्ति चेत् एकं। पुल्लिङ्गशब्दः अस्ति चेत् एकः। स्त्रीलिङ्गशब्दः अस्ति चेत् एका इति एवं प्रकारेण प्रयोगं कुर्मः। फलम्। एकं फलम्। एकं फलम्। एकः ग्रन्थः। एकः ग्रन्थः। पत्रिका। एका पत्रिका। इदानीम् अहं शब्दान् वदामि। भवन्तः एकम्, एकः, एका एतेषु उचितं रूपं योजयन्तु। उत्पीठिका। एका उत्पीठिका। ग्रन्थः। एकः ग्रन्थः। वृक्षः। एकः वृक्षः। मन्दिरम्। एकं मन्दिरम्। कङ्कणम्। एकं कङ्कणम्। दण्डः। एकः दण्डः। मार्गः। एकः मार्गः। लेखनी। एका लेखनी। अङ्कनी। एका अङ्कनी। दन्तकूर्चः। एकः दन्तकूर्चः। सुधाखण्डः। एकः सुधाखण्डः। एकम्। एकं पुष्पम् अस्ति। एकं पुस्तकम् अस्ति। एकः
एकः दण्डः अस्ति। एकः चमसः अस्ति। एका अङ्कनी अस्ति। एका पत्रिका। फलम् एकं फलम् अस्ति। फलद्वयम् अस्ति। पुस्तकद्वयम् अस्ति। फेनकद्वयम् अस्ति। चमसः एकः चमसः अस्ति। चमसद्वयम् अस्ति। चषकद्वयम् अस्ति। सुधाखण्डद्वयम् अस्ति। अङ्कनी एका अङ्कनी अस्ति। अङ्कनीद्वयम् अस्ति। मापिकाद्वयम् अस्ति। पत्रिकाद्वयम् अस्ति। द्वयम् ग्रन्थः ग्रन्थद्वयम् अस्ति। कोशः कोशद्वयम् अस्ति। पत्रिका पत्रिकाद्वयम् अस्ति। लेखनी लेखनीद्वयम् अस्ति। फलम् फलद्वयम् अस्ति। मन्दिरम् मन्दिरद्वयम् अस्ति। इदानीम् अहं कानिचन चित्राणि दर्शयामि। अत्र किं किं द्वयम् अस्ति वदतु। लेखनी लेखनी द्वयम् अस्ति। महिला महिला द्वयम् अस्ति। कन्दुकः कन्दुकः द्वयम् अस्ति। कन्दुकद्वयम् अस्ति। कन्दुकद्वयम् अस्ति। पुस्तकम् पुस्तकद्वयम् अस्ति। पुरुषः पुरुषद्वयम् अस्ति। गृहम् गृहद्वयम् अस्ति। कूर्चः कूर्चद्वयम् अस्ति। दूरवाणी द्वयम् अस्ति। कुञ्चिकाद्वयम् अस्ति। कङ्कणद्वयम् अस्ति। मालाद्वयम् अस्ति। सङ्गणकम् सङ्गणकद्वयम् अस्ति। इदानीं भवन्तः द्वयम् इत्यस्य उपयोगं कृत्वा वाक्यं वदतु। पादद्वयम् अस्ति। हस्तद्वयम् अस्ति। मम समीपे लेखनीद्वयम् अस्ति। उत्तमम्। कर्णद्वयम् अस्ति। कर्णद्वयम् अस्ति। कर्णद्वयम् अस्ति। उत्तमम्। मम समीपे पुस्तकद्वयम् अस्ति। उत्तमम्। नेत्रद्वयम् अस्ति। मम समीपे फलद्वयम् अस्ति। उत्तमम्। एतस्याः मुखे दन्तद्वयम् अस्ति। मम अनुजाद्वयम् अस्ति। मम अनुजद्वयम् अस्ति। मम अनुजद्वयम् अस्ति। उत्तमम्। सुधाखण्डद्वयम् अस्ति। मापिकाद्वयम् अस्ति। अब आप लोग एक दृश्य देखेंगे जिसमें इनका प्रयोग किया गया है। भोः भोः किमपि ददातु भोः। किमर्थं भोः याचनं करोति? अहं निर्धनः, मम समीपे किमपि नास्ति। सत्यं वा?
सत्यं भवान् निर्धनः एव, यतः भवतः समीपे एकं रूप्यकमपि नास्ति। सत्यमेव। परन्तु भवतः पादद्वयम् अस्ति खलु? आम्, पादद्वयम् अस्ति। एवं करोतु, भवतः पादद्वयं मह्यं ददातु, अहं 10,000 रूप्यकाणि ददामि। न ददामि भोः। एकं पादं ददातु, अहं 10,000 रूप्यकाणि ददामि। सर्वथा न ददामि। भवतः हस्तद्वयम् अस्ति खलु? तदपि न ददामि। हस्तद्वयं ददातु, अहं 20,000 रूप्यकाणि ददामि। गच्छतु भोः, न ददामि। तर्हि एकं हस्तं ददातु, अहं 20,000 रूप्यकाणि ददामि। सर्वथा न ददामि। भवतः नेत्रद्वयम् अस्ति खलु? एकं नेत्रं मह्यं ददातु, अहं 50,000 रूप्यकाणि ददामि। 50,000 रूप्यकाणि किं 1,00,000 रूप्यकाणि ददाति चेदपि न ददामि। तत्तु अमूल्यम्। सत्यं वा? आं भोः, शरीरस्य एकैकम् अङ्गं तावत् अमूल्यं। तदेव पृच्छति किल, कीदृशः मूर्खः भवान्। मित्र, तदा भवानेव उक्तवान् खलु अहं निर्धनः इति। परन्तु भवतः अनेकलक्षमूल्ययुतं शरीरम् अस्ति। प्रथमं तस्य महत्त्वं जानातु। सत्यम्, इदानीम् अहं ज्ञातवान्। अहं निर्धनः नास्मि, अहं श्रीमान् अस्मि। इतः परं कस्यापि पुरतः अहं याचनां न करिष्यामि। साधु मित्र, साधु। अहो जाह्नवी, कथम् एतावन्ति पुस्तकानि? अहं ग्रन्थालयं गतवती आसम्, ततः बहूनि पुस्तकानि आनीतवती। कीदृशपुस्तकानि तानि? एकं महाकाव्यं, नाटकद्वयं, पद्यकाव्यद्वयं च आनीतवती। नाटकद्वयं? कस्य? नाटकद्वयमपि कालिदासस्य एव। एवं वा? अहं भासस्य नाटकद्वयं पठितवती, कालिदासस्य एकमेव पठितवती। तर्हि एवं करोतु, अहं भवत्यै एतत् नाटकद्वयमपि दिनद्वयं ददामि, भवती अपि पठतु। बहु समीचीनं। मम समीपे पत्रिकाद्वयम् अस्ति। यदि भवती इच्छति तर्हि भवत्यै अपि ददामि। मास्तु भोः, मम परीक्षायाः निमित्तं मासद्वयमेव अस्ति, तावता बहु पठनीयमस्ति। अस्तु, तथैव करोतु, तदनन्तरमेव पठतु। धन्यवादाः। स्वागतम्। एकं महाकाव्यं, नाटकद्वयं, एकं पादं ददातु। भवतः नेत्रद्वयम् अस्ति खलु? वयम् इदानीम् एकं सुभाषितं शृणुमः। यस्तु संचरते देशान्, यस्तु सेवेत पंडितान्, तस्य विस्तारिता बुद्धिः तैलबिन्दुरिवाम्भसि। यस्तु संचरति देशान्, यस्तु सेवेत पंडितान्, तस्य विस्तारिता बुद्धिः तैलबिन्दुरिवाम्भसि। सुभाषितस्य अर्थः एवमस्ति, यः देशसञ्चारं करोति, यः विदुषां सहवासं करोति, तस्य बुद्धिः विकसिता भवति। यथा जले पतितः तैलबिन्दुः सर्वत्र व्याप्तः भवति, तथा यः देशसञ्चारं करोति,
यः विदुषां सहवासं करोति तस्य बुद्धिः विकसिता भवति। सुभाषित का अर्थ ये है, जो व्यक्ति देशाटन करता है तथा जो पंडितों ज्ञानियों की सेवा करता है तथा उनका सानिध्य रखता है, उस व्यक्ति का ज्ञान अपने आप बढ़ जाता है। वह उसी प्रकार ज्ञानी बन जाता है जिस प्रकार तेल बिंदु के पानी में गिरने से वह पूरे पानी में फैल जाता है। इदानीम् एकां कथां वदामि। एकः ग्रामः, ग्रामस्य पार्श्वे एका नदी प्रवहति स्म। नद्याः तीरे एकः आश्रमः आसीत्। तत्र एकः गुरुः निवसति स्म। तत्र बहवः शिष्याः विद्यार्जनं कुर्वन्ति। एकस्मिन् दिने गुरुः शिष्यैः सह नौकया नद्याः अन्यतीरं प्रस्थितवान्। नद्यां गमनसमये पुरतः अन्या नौका आगच्छन्ती आसीत्। तस्यां नौकायां बहवः जनाः आसन्। यदा ते पश्यन्तः आसन् तदा एव सा नौका नदीस्थां काञ्चित् महतीं शिलां घट्टयित्वा भग्ना अभवत्। नौकायां स्थिताः जनाः नद्यां पतित्वा मरणं प्राप्तवन्तः। तद्दृष्ट्वा गुरुः शिष्यान् उक्तवान्, पश्यन्तु, नौकायां कोऽपि एकः दुष्टः आसीत्। तस्य कारणतः निरपराधिनः अन्ये सर्वे मरणं प्राप्तवन्तः। अतः एव वदन्ति, एकः पापानि कुरुते, अन्ये फलम् अनुभवन्ति। तदा शिष्याः तत् न अङ्गीकुर्वन्ति। एकः वदति, गुरो, एकः पापानि कुरुते, अन्ये फलम् अनुभवन्ति, एतद् अन्यायं खलु? गुरुः तदा किमपि उत्तरं न वदति। मन्दहासं कृत्वा मौनं तिष्ठति। ते नद्याः अन्यतीरं प्राप्तवन्तः। नदीतीरे गमनसमये एकः शङ्खः दृश्यते। शिष्यः एकः शङ्खं गृहीत्वा इतस्ततः भ्रामयति। शङ्खस्य अन्तः बह्व्यः पिपीलिकाः आसन्। तासु एका पिपीलिका शिष्यस्य हस्तम् अदशत्। तदा अतीव क्रुद्धः शिष्यः तं शङ्खं नद्यां क्षिप्तवान्। पिपीलिकाः सर्वाः मरणं प्राप्तवत्यः। तद्दृष्ट्वा गुरुः वदति, पश्यन्तु, एका पिपीलिका भवतां मित्रस्य हस्तम् अदशत्, किन्तु तस्याः कारणतः सर्वाः पिपीलिकाः मरणं प्राप्तवत्यः। अतः एव वदन्ति, एकः पापानि कुरुते, तस्य फलं सर्वेपि अनुभवन्ति इति। इदानीं शिष्याः गुरोः वचनस्य अन्तरार्थं ज्ञातवन्तः। ते तद् अङ्गीकृतवन्तः। कथायाः अर्थं ज्ञातवन्तः किल? धन्यवादः। नमो नमः। नमो नमः। अब ये पाठ समाप्त होता है। अगले पाठ में फिर मिलेंगे। तब तक के लिए धन्यवाद।